वयं उत्थाय अतिथिनां वयम् अत्र अतिथीनां हार्दं स्वागतं व्याहरामः। कृपया उपविशन्तु। अत्यन्तं हर्षस्य अयम् अवसरः यत् अद्वै शेर्पा महोदयाः इमाः अत्र मुख्यातिथयः सन्ति। It is our great pleasure to have as honorable chief guest of this program, Ms. Keshang Bai Sherpa Madam, IRS, who is presently member secretary of the NCTE, is present here. ते एते अत्र विशिष्टातिथिरूपेण विलसन्ति। शर्मावर्याः तेषामपि स्वागतम्। एवं च अत्र परिसरस्य रमेश्वर्याः तेषामपि वयं स्वागतं व्याहरामः। एवं अत्र ITEP कार्यक्रमस्य अत्र अस्य स्वागतं व्याहरामः। सम्प्रति अस्माकं परम्परानुगुणं कुलगीताय कुलगीतं गायामः। धन्यवादाः। एवं परिसरस्य सहनिदेशकान् आचार्य वैएस रमेश्वर्य। अतः आनन्दस्य गर्वस्य च अयं मुहूर्तः। अस्मिन् मुहूर्ते वयम् आनन्दम् इमं प्रकटयामः। अस्माकं प्रार्थनाम् अङ्गीकृत्य ITEP कार्यक्रमस्य एकीकृत शिक्षक शिक्षा पाठ्यक्रमस्य ये मूल स्थान दातारः सन्ति
पाठ्यक्रमस्य मान्यतां दातुं ये उत्सुकाः भवन्ति तादृशाः NCTE संस्थायाः या मेंबर सेक्रेटरी सचिव अस्ति सा सुश्रीः केसांगा वाई शेरपा महोदया अत्र अस्माकं मध्ये मुख्यातिथिरूपेण अस्य सम्पूर्ति समारोहस्य मुख्यातिथिरूपेण अत्र उपस्थिता अस्ति। वयं स्वागतं व्याहरामः तस्यै। अस्माकं एकीकृत शिक्षक शिक्षा कार्यक्रमस्य यः चतुर्वर्षीय पाठ्यक्रमः अस्ति BA B.Ed संस्कृतमिति, तस्य पाठ्यक्रमस्य संरचनायाः तस्मै महोदयाय अहं स्वागतं व्याहरामि। NCTE संस्थायाः एव समन्वयकाः सन्ति NMM इत्यस्य डॉक्टर अभिमन्यु यादव महोदयः। सः अत्र अस्य सम्पूर्तिसत्रस्य विशिष्टातिथिरूपेण उपस्थितः। तस्मै महोदयाय अहं स्वागतं व्याहरामि। महोदयः अत्र उपस्थितः अस्ति, तस्मै अपि अहं स्वागतं व्याहरामि कार्यक्रमस्य अध्यक्षरूपेण। अस्माकं चतुर्वर्षीयः एकीकृत शिक्षक शिक्षा कार्यक्रमः इंटीग्रेटेड ऐषमः आरब्धः अस्ति। एतस्य कार्यक्रमस्य अयं लाभः अस्ति, इदानीं शास्त्री वर्षत्रयं शिक्षाशास्त्री वर्षद्वयम् आहत्य 5 वर्षाणाम् अध्ययनकालः आसीत्। परन्तु सम्प्रति अनेन कार्यक्रमेण छात्राणां बहूनाम् अत्र 60 विश्वविद्यालय उच्च संस्थासु यद्यपि स्वीकारः अस्ति NCTE द्वारा, परन्तु तासु संस्थासु अस्माकं केन्द्रीय संस्कृत विश्वविद्यालयस्य 3 परिसराः इति NCTE कृते वयम् आधमर्दाः। सुश्री शेरपा महोदया अत्यन्तं कुशल प्रशासनिका अस्ति। NCTE इत्यस्याः संस्थायाः रूप कलेवरमेव परिवर्तनं कृतवती। बहु कार्यं करोति, बहु किञ्चित् तत्र चैतन्यम् आनेतुं चिन्तयति। अस्माकं ITEC मध्ये ये छात्राः अत्र भागं गृह्णन्ति अथवा प्रवेशं लब्धवन्तः, तेषां नवागन्तुकानां 15 दिनानाम् अथवा द्विसाप्ताहिक दीक्षारंभ प्राक्शास्त्री छात्राणां शिक्षाचार्य छात्राणां च दर्शनं कर्तुं तैः सह संवदितुम् अत्र एवं 3 परिसरेषु एकीकृत शिक्षक शिक्षा कार्यक्रमः समारब्धः अस्ति। अस्य कार्यक्रमस्य लाभाय परिणामाय वयं प्रतीक्षां वक्ष्यामः एव, प्रतीक्षां कुर्मः। इदानीं 15 दिवसीय द्विसाप्ताहिक दीक्षारंभ कार्यक्रमे अस्माकं परिसरे सितंबर मासस्य 17 दिनाङ्कतः इदानीम् अद्य अक्टोबर मासस्य 1 दिनाङ्कं यावत् द्विसाप्ताहिके अस्मिन् दीक्षारंभ कार्यक्रमे वयं प्रातः 8 वादनतः सायं 6 वादनपर्यन्तं निरन्तरम् एतेषां नवागन्तुक छात्राणां संस्कृत अनभिज्ञानां बहूनां संस्कृत अभिज्ञानां किञ्चित् अभिज्ञानां छात्राणां च सम्मेलने वयं बहुविधानि सत्राणि कारितवन्तः। बहवः विद्वांसः प्रेरितवन्तः, बहून् गतिविधीन् वयं आयोजितवन्तः। बाह्याः विशेषज्ञाः, आन्तरिक परिसरीय विशेषज्ञाः अस्माकं एव अत्र मध्ये सन्ति। ITEC छात्राः 80 संख्याकाः, 80 अधिकसंख्याकाः अत्र सन्ति। अस्माकं शिक्षाशास्त्री प्रथमवर्षस्य छात्राः, तस्मिन् पार्श्वे सन्ति शिक्षाशास्त्री द्वितीयवर्ष छात्राः। अपि उज्ज्वलं वयं स्वीकुर्मः, उज्ज्वलं वयं कामयामहे।
भवन्तः सर्वेपि संस्कृतस्यापि रक्षणं विधास्यन्ति, आङ्ग्लभाषायाः अपि उद्धारणं करिष्यन्ति, आधुनिकतायाः अपि रक्षणं करिष्यन्ति। विशिष्य भारतीयतायाः रक्षणं, भारतीयतायाः अवगाहनं भवन्तः कुर्वन्तः अस्य कार्यक्रमस्य प्रथम भवन्तः छात्राः अन्येषाम् आगामि सत्रेषु ये आगमिष्यन्ति तेषां कृते भवन्तः मार्गदर्शकाः भविष्यन्ति इति विश्वस्य पुनरेकवारं सर्वेभ्यः अहं स्वागतं व्याहरामि। ऑनलाइन माध्यमेन ये परिसरद्वयस्य छात्राः सन्ति तेभ्यः सर्वेभ्यः अपि छात्रेभ्यः अहं स्वागतं व्याहरामि। तत्रत्य निदेशकेभ्यः पुनः तत्रत्य कार्यक्रमस्य समन्वयकेभ्यः विद्याशाखा अध्यक्षेभ्यश्च वयं स्वागतं व्याहरामः। सत्कृतेः वयम् अतिथीनां स्वागताय, अतः सर्वादौ अस्य कार्यक्रमस्य मुख्यातिथिरूपेण समागताः सन्ति सुश्री केसाङ्ग् वै शेर्पा महोदयाः। तासां राङ्कवप्रदानेन स्वागतं व्याहर्तुं सम्माननं कर्तुं च अहम् अनुरुन्धे। परिसरस्य तेषां स्वागताय आचार्यान् वै.एस्. रमेश्वर्यान् समुदरुन्धे कृपया आचार्याः संस्कृतसंवर्धनप्रतिष्ठानस्य निदेशकाः सन्ति, संस्कृताय दग्धचित्ताः वर्तन्ते। पुनः अभिमन्यु यादववर्याः सन्ति, तेषां स्वागताय अहं डॉक्टर कैलासचन्द्र कार्यक्रमस्य शोभां वर्धयामः। एवं सर्ववर्याणां सम्मानार्थम् एवं च अस्य परिसरस्य स्वागतं भवतु इति मंचस्थानाम् अतिथीनां स्वागतं विधाय वयं कृतकृत्याः स्मः। सम्प्रति अस्य कार्यक्रमस्य सारस्वतातिथिरूपेण अत्र समुपलब्धाः सन्ति, तेषां महत्यानुकथनाय निर्दिष्टाः सन्ति। अतः सर्वप्रथमं जयपुर परिसरात् श्री विशाल डांगी कश्चित् छात्रः अस्ति। सः हिंदी भाषायां स्वकीयं दीक्षारंभ कार्यक्रम, जहाँ माथे का चंदन संस्कृत है, भारत का वंदन संस्कृत है, गौरव का मर्दन संस्कृत है, लोटा अभिनंदन संस्कृत है। संस्कृत राव नहीं, दुर्भाव नहीं, बंदूक नहीं, संदूक नहीं, दूषित भाव नहीं, ना ही संस्कृत अभिलाषा है जो याद दिलाए हमें प्राचीनता और साहित्य। संस्कृत हमारी भारत माता की आशा है, भारत माता की आशा है। माँ सरस्वती को नमन करता हूँ, सभी गुरुजनों को प्रणाम करता हूँ। संस्कृति जो हमारी और आप सभी की प्रेरणा स्रोत है। मेरा प्रथम दिन जब मैं संस्कृत विश्वविद्यालय में प्रवेश किया तो सामने देखा कि माँ सरस्वती विराजमान है, तब ये एहसास हुआ कि आज साक्षात में विद्या रूपी मंदिर में प्रवेश कर रही हूँ। 15 दिनों से हमारा यह शिविर चल रहा है। में तो अपनी पादुकाओं को बाहर उतार कर जाते और माथा चूम कर जाते। ऐसी कक्षा में हम प्रवेश करते हैं, ऐसी माटी से हम जुड़े हुए हैं। अनुशासन की महत्वता कितनी होती है, अनुशासन क्या होता है और अनुशासन की लगन कितनी होती है, हमारे गुरुदेव से सीखा है, हमारे गुरुवर से सीखा है। कहा जाता है कि जब स्वामी विवेकानंद ने कहा था कि अगर मुझे 100 ऊर्जावान युवा मिल जाए तो मैं इस देश की दशा और दिशा दोनों बदल कर रख सकता हूँ,
तो हम तो इतने हैं, हम चाहें तो संस्कृति का परचम पूरे भारत पूरे विश्व में लहरा सकते हैं। हम कुछ भी कर सकते हैं। हम हमारी यूथ के उद्बोधन विश्व से लेकर दुनिया भारत इस संस्थान से कर सकते हैं। तो आइए हम आज शंखनाद करते हैं, हमारी संस्कृति का विश्लेषण करते हैं, आज संकल्प लेते हैं कि हम संस्कृति क्या है पूरी दुनिया को बताकर रहेंगे, पूरे विश्व को बताकर रहेंगे। श्री दिव्यांशु शीघ्रम् आगन्तव्यम्। अवकाशः आसीत् तदा मम संस्कृते गतिः न आसीत्। इदानीं यदा अहं पुनः आगतः अस्मि तर्हि अत्र सर्वत्र वातावरणं सम्यक् संस्कृतमय अस्ति, सुरम्य अस्ति। तर्हि अहं पुनः संस्कृतं मुखे आगतः, पुनः श्रवणकौशलं मम समयपालनम् इति अस्माभिः शिक्षितमस्ति। पुनः एका इतोपि वार्ता वर्तते यद् वयम् ऐटेप् कृत्वा किमपि कर्तुं शक्नुमः, यतोहि ज्ञानेन वयं कस्मिन्नपि सर्वकारीयसेवायां वयं गन्तुं शक्नुमः। पुनः वयं संस्कृतं पठित्वा भारतीयसंस्कृतेः रक्षणं कर्तुं शक्नुमः इति उक्त्वा अहं विरमामि। धन्यवादः। शीघ्रतां करोतु परम्। Good morning to the honorable judges, respected teachers and my dear friends. Today I am here to express my views about ITEP, what we have done in ITEP and what can done. So I came from a CBSE background. In the year 2022, I got admission in Central Sanskrit University, Jaipur campus. The main objective of this university is that it is the mother of all languages, because Sanskrit is the mother of all languages. It's our mother language. ITEP, Integration Teacher Education Program, in which integration means to combine one or two subjects together to form a new subject and to develop it more effectively so that students could not face any issues. In the 15 days integration program, we introduced discipline, the discipline development skill. One of the foundation aspects of being an ideal teacher is the ability to create a disciplined learning environment. And our teachers are promoting us to develop discipline skills in ourselves. Secondly, the importance of time management. In today's world, time management is crucial for both teachers and students. It is a crucial role. We can maintain discipline. Our development had started 15 days spoken Sanskrit classes in the morning for 2 hours so that students can learn the language. To conclude, becoming an ideal teacher is not a one-time opportunity, but it's a continuous journey. My role as future teacher is to inspire curiosity. Thank you. I would be lying. Although teaching are not something that can be counted, still I learn and experience many things. These days have been totally amazing and knowledgeable for me. Every day I learn something new. When I came here, I thought I would have to face many problems like trying to understand what the teachers say and making friends, as I have like disciplines and how to behave to the teachers and relatives, parents and girls and even myself. I also learned here the importance of cleanliness and before coming to this university, anything which not in the syllabus considered as out of syllabus and not taught by the teacher in school. So now I am grateful for my. Thank you. अग्रिमक्रमे भोपाल परिसरस्य छात्रः श्री समर्थव्यासः अत्र प्रार्थ्यते संस्कृतभाषायां स्वानुभवकथनं श्रावयितुम्।